ब्रह्म वैवर्त पुराणम गणेश कंडः षट्चत्वारिंशोऽध्यायः परशुरामागमगणे तत्कंडश्रवणफलवर्णनम् नारायण उवाच स्तुत्वा तां परशुरामासौ हर्ष संफुल्लमानसः स्तोत्रेण हरेणोक्तेन सत्तुष्टावगणाधिपम् पूजां चकार भक्त्या च नैवेद्यैर्विविधैरपि धूपैर्दीपैश्च गन्धैश्च पुष्पैश्च तुलसीं विना सम्पूज्य भातरं भक्त्या सर्रामशङ्करज्ञया गुरुपत्नीं गुरुं नत्वा गमनं कर्तुमुद्यतः नारद उवाच पूजां भगवतश्चक्रे रामो गणपतिर्यदा नैवेद्यैर्विविधै पुष्पै तुलसीं च विनाखतम् तुलसी सर्वपुष्पाणां मान्या धन्या मनोहरा कथं पूतां सारभूतां न गृह्णाति गणेश्वरः नारायण उवाच शृणु नारद वक्ष्येऽहम् इतिहासं पुरातनम् ब्रह्मकल्पस्य वृत्तान्तं निगूढं च मनोहरम् एकदा तुलसीदेवी प्रोद्भिन्न नवयौवना तीर्थं भ्रमन्ति तपसा नारायणपरायणा ददर्श गङ्गातीरे सा गणेशं यौवनान्वितम् अतीव सुन्दरं शुद्धं सस्मितं पीतवाससम् चन्दनोक्षित सर्वाङ्गं रत्नभूषणभूषितं ध्यायन्तं कृष्णपादाब्जं जन्म मृत्युजरापहं जितेन्द्रियाणां प्रवरम् योगीन्द्राणां गुरुर्गुरुं स्वरूपहार्यं निष्कामं सकामातमुवाचः तुलसी उवाच अहो ध्यायसि किं देव शान्तरूप गजानन कथं लम्बोदरो देहो गजवक्त्रं कथं तव एकदन्त कथं वक्त्रे वदामुत्र च कारणं त्यजध्यानं महाभाग सायंकाल उपस्थितः इत्युक्त्वा तुलसीदेवी प्रजाहास पुनः पुनः परं चेतसे दग्धासा कामवाणे सुदारुणैः गणेशस्य प्रदानाङ्गे दत्त्वा किञ्चिज्जलं मुने जगानतर्जन्यग्रेण निष्पन्दं कृष्णमानसम् बभूवध्यानभग्नं च तस्य नारदचेतनं दुःखं च ध्यानभेदेन तद्विच्छेदो हि शोकदः
ध्यानं त्यक्त्वा हरिं स्मृत्वा चापश्यत्तमिनीं पुरः नवयौवनसम्पन्नां सस्मितां कामपीडितां लम्बोदरश्च तां दृष्ट्वा परं विनयपूर्वकम् उवाच सस्मितशान्तः शान्तां कामातुरावशी गणेश्वर उवाच का त्वं वत्स कस्य कन्या मातर्मां ब्रूहि किं शुभे पापदोषुभधशस्वध्यानभङ्गस्तपस्विनां कृष्णकरोतु कल्याणं हन्तु विघ्नं कृपानिधिः तद्ध्यानभङ्गजाद्दोषान् नाशुभं स्यात्तु ते शुभे गणेशवचनं श्रुत्वा तमुवाच स्मरातुरा सस्मितं सकटाक्षं च देवं मधुरया गिरा तुलसी उवाच धर्मात्मजस्य कन्याहम् अप्रौढा च तपस्विनी तपस्यामे स्वामिनोर्ते त्वं स्वामी भव मे प्रभो तुलसी वचनं श्रुत्वा गणेश श्रीहरिं स्मरन् तामुवाच महाप्राज्ञः प्राज्ञीं मधुरया गिरा गणेश उवाच हे मातर्नास्ति मे वाञ्छा घोरे दारपरिग्रहे दारग्रहो ये दुःखाय न सुखाय कदाचन हरे भक्तेर्व्यवायश्च तपस्या नाशकारकः मोक्षद्वारकपाटश्च भवबन्धनपाशकः गर्भवासकरशस्वतत्त्वज्ञाननिकृन्तकः संशयानां समारम्भो यस्त्याज्यो वृषलैरपि गेहोहकरणानां च सर्वमायाकरण्डकम् साहसानां समूहश्च दोषानां च विशेषतः निवर्तस्व महाभाये पश्यान्यं कामुकं पतिं कामुकेनैव कामुक्याः सङ्गमो गुणवान् भवेत् इत्येवं वचनं श्रुत्वा कोपात् सा तं शशापः दारास्ते भविता साध्वी गणेश्वर न संशयः इत्याकर्ण्य सुरश्रेष्ठस्तां शशाप शिवात्मजः देवि त्वमासुरग्रस्ता भविष्यसि न संशयः तत्पश्चान्महता शापात् वृक्षस्त्वं भवितेति च महातपस्वीत्युक्त्वा तां विरराम च नारद शापं श्रुत्वा तु तुलसी सारुरोध पुनः पुनः तुष्टाव च सुरश्रेष्ठं सप्रसन्न उवाच ताम् गणेश्वर उवाच पुष्पाणां सारभूता त्वं भविष्यसि मनोरमे कलांशेन महाभागे स्वयं नारायणप्रिया प्रिया त्वं सर्वदेवानां श्रीकृष्णस्य विशेषतः
पोत विमुक्तिदानॄणां मया भोग्यान नित्यशः इत्युक्त्वा तां सुरश्रेष्ठो जगमतपसि पुनः हरेराराधनव्यग्रो बदरे सन्निधिं ययौ जगाम तुलसी देवी हृदयेन विधूयता निराहारा तपश्चक्रे पुष्करे लक्षवर्षकम् पश्चान्मुनीन्द्रशापेन गणेशस्य च नारद सा प्रिया शङ्खचूडस्य बभूव सुचेरं मुने ततः शङ्करशूलेन सममारा सुरेश्वरः सकलांशेन वृक्षत्वं ययो नारायणप्रिया कथितश्चेतिहासस्ते श्रुतो धर्मकुकात् पुरा मोक्षप्रदश्च सारश्च पुराणेन प्रकीर्तितः ततः परशुरामोऽसौ जगमतपसेवनम् प्रणम्य शङ्करं दुर्गा सम्पूज्य च गणेश्वरम् पूजितो वन्दितः सर्वैः सुरेन्द्रमुनिपुङ्गवैः पार्वती शिव सान्निध्ये सुखं तस्थो गणेश्वरः इदं गणपतिखण्डं यशृणोते समाहितः सर्राजसूययज्ञस्य फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं श्रीगणेशप्रसादतः धीरं धीरं च धनिनं गुणिनं चिरजीविनम् यशस्विनं पुत्रिणं च विद्वांसं सुखभीश्वरं जितेन्द्रियाणां प्रवरं दातारं सर्वसम्पदां सुशीलं च सदाचारं प्रशंस्य वैष्णवं लभेत् अहिंसकं दयालुं च तत्त्वज्ञानविशारदम् भक्त्या गणेशं सम्पूज्य वस्त्रालङ्कारचन्दनैः श्रुत्वा गणपतेखण्डं महावन्द्या प्रसूयते मृतवत्ता काकवन्द्या धम्मन् पुत्रं लभे ध्रुवम् अदोष्य दूषणपरा शुद्धा चैव लभेत्सुतम् सम्पूर्णं ब्रह्म वैवर्तं श्रुत्वा यल्लभते फलं तत्फलं लभते मर्त्यः श्रुत्वेदं खण्डमुत्तमम् वाञ्छां कृत्वा तु मनसि शृणोति परमस्थितः तस्मै ददाति सर्वेष्टं शूरश्रेष्ठो गणेश्वरः श्रुत्वा गणपतेखण्डं विघ्ननाशाय यत्नतः स्वर्णयज्ञोपवीतं च श्वेतच्छत्रं च माल्यकम् प्रदीयते वाचकाय स्वस्तिकं तिल्लड्डुकान् परिपक्वफलान्येव देशकलोद्भवानि च इति श्रीब्रह्मवैवर्तमहापुराणे गणपतिखण्डे नारदनारायणसंवादे परशुराम गमनगणैस्तत्खण्डश्रवणफलवर्णनं नाम षट्चत्वारिंशोऽध्यायः समाप्तमिदं श्रीब्रह्मवैवर्तपुराणस्य तृतीयं महागणपतिखण्डम्।